ಶ್ರೀ ಆದಿಶಂಕರಾಚಾರ್ಯ ವಿರಚಿತಂ ಶ್ರೀಮಂತ್ರಾಜಪದಸ್ತೋತ್ರಂ ಶ್ರೀರಂಗನಾಮಾಂಸ ಮಹಾದೇಶಿಕಾಯ ಶ್ರೀ ನರಸಿಂಹ ಮಂತ್ರಾಜಪದಸ್ತೋತ್ರಂ ಶ್ರೀ ಈಶ್ವರ ಉವಾಚ उत्तोत्फुल्लविशालाक्षं विपच्चय दीक्षितं निनादस्तत्त विश्वाण्डं विष्णुम् उग्रं नमाम्यहं श्री ईश्वर उवाच उत्तोत्फुल्लविशालाक्षं विपच्चय दीक्षितं निनादत्रस्तविश्वाण्डं विष्णुम् उग्रं नमाम्यहं सर्वैरवध्यतां प्राप्तं सबलौघं दितिसुतं नखाग्रे शकले चक्रे यस्तं वीरं नमाम्यहं पदावष्टब्धपातालं मूर्धाविष्टत्रिविष्टपं भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहं ज्योतिंष्यर्केन्दुनक्षत्र ज्वलनादित्यनुक्रमात् ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यहं सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति न मां याध्यं तमहं सर्वतोमुखं नरसिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहं यन्नात्मस्मरणात् भीताः भूतवेतालराक्षसाः रोगात् आयाच्च प्रणश्यन्ति भीषणं तं नमाम्यहं सर्वोऽपि यं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया दुष्टः यस्तं भद्रं नमाम्यहं साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगुणान्वितं भक्तानां नाशयत्यस्तु मृत्युं नमाम्यहं साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितं भक्तानां नाशयत्यस्तु मृत्युं नमाम्यहं नमस्कारात्मकं यस्मै विधाय आत्मनिवेदनं त्यक्तदुःखोऽखिलान् कामान् अश्नं तं नमाम्यहं नमस्कारात्मकं यस्मै विधाय आत्मनिवेदनं त्यक्तदुःखोऽखिलान् कामान् अश्नं तं नमाम्यहं दासभूतास्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहं दासभूतास्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहं शङ्करेणादरात् प्रोक्तं पदानां तत्त्वनिर्णयम् त्रिसन्ध्यं य पठेत् तस्य श्रीर्विद्यायुष्यविवर्धते श्रीः विद्या आयुष्यवर्धते शङ्करेणादरात् प्रोक्तं पदानां तत्त्वनिर्णयं त्रिसन्ध्यं य पठेत् तस्य श्रीः विद्यायुष्यवर्धते इति श्रीमन्त्राज स्तोत्रं समाप्तम्।